गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः दशकम् मुपद वामनावतारं चक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीवितनु क्रदुवर्धिदोष्मा विक्रान्तिमान् भलीनसुरात्रिलोकी चक्रे वशेष तव चक्रमुखादभेदः पुत्रार्तिदर्शनवशाददिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदिदं हि पयोव्रताख्यं सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधो त्वयि निलीनमतेरमुक्ष्या श्यामश्च दुर्भुजवपु स्वयमाविरासि नम्राञ्च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासि त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूदच प्रगडवैष्णवदिव्यरूपम् ी श्रवणपुण्यदिने भवन्दम् पुण्याश्रमं तमभिवर्षति पुष्पवर्षैर्हर्षाकुले सुरकुले कृदतूर्यघोषे बध्वाञ्जलिं जय जयेतिनुध पितृभ्याम् त्वं तत्क्षणे पडुतमं वडुरूपमाधा तावत् प्रजापदिमुखैरुपनीय मग्नीदण्डाधिनाक्षवलयादिभिरर्च्यमानः दे दीप्यमानवपुरीश कृताग्निकार्यस्त्वं प्रास्थिता बलिगृहं प्रवृदाश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राग्व्यावृण्वतेव धरणीं चलयन्न छत्रं परोष्मतिरणार्थमिवादधानो दण्डं च दानवजनेक्ष्विव संनिधातुं ताम् नर्मदोत्तरतडे हयमेधशालामासे दुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वाङ्किमेष दहनूनु सनत्कुमारो योगीनुकोयमिति शुक्रमुखै रम्यरूपमसुरपुलकावृताङ्गं भक्त्या समेत्य सुकृति परिणिज्य पादौ तत्तोऽयमन्वधृत मूर्धनितीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु तदिदं दिदिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाळ्यं सा त्वं विभो गुरुपुरालय पालयेधा